पुरुषं जगत् शिवेन वचसा वागिर्चाश्चावधामसै यथा न सर्वमिज्जगति क्षुभगं समना असत अध्यवाच दधिवक्ता प्रथमो दिव्योऽभिषक अहेगश्च सर्वाङ्गं भयन् सर्वाश्च यातधान्यः असप्यस्ताम्रो अर्णवतबभ्रस्य मङ्गलः ये च मागं रुद्रावितो दिक्षुश्रिता सहस्रशो वैशाखं हेडयीमहे असप्यावसत्पतनीलग्रीवा विलोहितः उतैनं गोपादशनदशनदहात्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्य उभयोरात्मयोज्याम् याश्च ते अस्ति शवः पराता भगवो वपान् अवतत्तदनुस्वगं सहस्राक्षसदेशुदे निशीर्यशल्यानां मुखा शिवो नः सुमना भवान् विध्यन्दनः कवर्धन विशल्यो भाणवागम् उत अनेशन्नस्य शव आभरस्य निशङ्क्यतिः या ते हेतर्मेडिष्टमहस्ते बभूवते तनुः तयास्मान् विश्वतक्षमय क्षमया परिपूजान् नमस्ते अस्त्वायुधायानाय तथाय दृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव तन्मने परिते धन्मनो हेतरस्मान् प्रणक्तु विश्वतः अथो व्ययशुद्धस्तवारे अस्मन्निते हितं शम्भवे नमः नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्रिशे पथे पथेनां पतये नमो नमो बप्लुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतने